शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं रामं गोविंदं तदिवामनं विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं रामं गोविंदं तदिवामनं विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं रामं गोविंदं तदिवामनं సనాతన పద్ధతిలో ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి సనాతన పద్ధతిలో ఈ రోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి జ్యేష్ఠ నక్షత్రంలో జన్మించిన 50 మందికి అనేక విధోక్త ఆశీర్వచనములు శుభాభినందనలు. మొదట జ్యేష్ఠ నక్షత్రం, తర్వాత ఆదిత్య గ్రహం, తర్వాత ఆశీర్వచనం. ఓం ఇంద్రో జ్యేష్ఠామను నక్షత్రమేది ఈశ్వరం వృత్రం వృత్రసూర్యే తారా తస్మిన్ భయమృతం ద్వారా క్షుధల్ధరే మధురిధందురిష్టం పురందరాయ వృషభాయ దిష్టవే అషాఢాయ సావానాయ మీడుషే ఇంద్రాయ జ్యేష్ఠాముదమద్వాల ఉరుం కృణోతు యజమానాయ లోకం ఇంద్రో వా కామయత ज्येष्ठल देवालाम विजयेयमिति सेतमिन्द्राय ज्येष्ठायै पुरोडाठमेकादशकमालं निर्ममं महाप्रीणां ततो वै ज्येष्ठल देवालाम अभ्यजयतु ज्येष्ठयो वै समानालाम विजयति ये तेन विषायजते योजेन देवं वेदा सोत्रजोति इन्द्राय स्वाहा ज्येष्ठायै स्वाहा ज्येष्ठाय स्वाहा विदित्यै स्वाहेति अधिदेवता प्रत्यधिदेवता सहित ज्येष्ठा नक्षत्राधिष्ठान देवतानुग्रह सिद्धिरस्तु. आदित्य ग्रह ओम आसत्ये रजसा वर्तमान विषयमृतं मत्यञ्च हिरण्येन सवितार्थेनादेवो याति भुवनाविपश्यन्नो अग्निर्दो तम्रुणीमहे होतारं विश्वमेधसम् अस्यैत्यस्य सुकृतुं कद्रुद्राय प्रचेदसे वीढुष्टमाय तव्यसे वोचेमशल्तमहूर्दे अधिदेवता प्रत्यधिदेवता सहित आदित्य ग्रहानुग्रह सिद्धिरस्तु. मित्र रवि सूर्य भानु खगपूष हिरण्यगर्भ मरीच्यादित्य सवित्रर्क भास्करेभ्यो नमः. छायामण्डले उषा सौद्या समेत श्री सूर्यनारायण परब्रह्मणे नमः. साष्टांग नमस्कारान् समर्पयामि. ओम उद्धन्यमानमस्यामेध्यम् अपपाप्मानं यजमानस्य हन्तु शिवानः सन्तु प्रतिष्ठदस्रः शन्नो माता पृथिवी तोकसाता शन्नो देवीरभीष्टये आपो भवन्तु वीतये शन्योरभिस्रवन्तु नः. वैश्वानरस्य रूपं पृथिव्यां परिस्रसा स्योनमाविशन्तु नः. यदिदं दिवो यदः पृथिव्याः संजज्ञाने रोदसी सम्बभूवतुः. उषान् कृष्णमवतु कृष्णमूषाः इहोभयोर्यज्ञियमागमिष्ठाः ऊतेः कुर्वाण यत्पृथिवीमचरः. गुहाकारमाखुरूपं प्रतीत्य तत्तेऽन्यक्तमिह सम्भरन्तः. शतं जीवेम शरदस्य वीराः ऊर्जं पृथिव्या रसमाभरन्तः. शतं जीवेम शरदः पुरुचीः वम्रीभिरनुमित्तं गुहासु श्रोत्रन्त उर्व्यपधिरा भवामः. प्रजापतिसृष्टानां प्रजानां क्षुधोपहत्यै सुवितन्नो अस्तु. उपप्रभिन्नमिषमूर्जं प्रजाभ्यः सूदं गृहेभ्यो रसमाभरामि. यस्य रूपं बिभ्रति मामविन्दत्
गुहा प्रविष्टागो शरीरस्य मध्ये तस्येदं विहतमाभरन्तः अथम्बट्कारमस्यां विधेम यत्पर्यपश्यत् शरीरस्य मध्ये उर्वीमपश्यत् जगतः प्रतिष्ठां तत्पुष्करस्यायतनाधिजातं पर्णं पृथिव्याः प्रथमगो हरामि याभिरगूहज्जगतः प्रतिष्ठाम् उर्वीमिमां विश्वजनस्य भर्त्रीं तान् शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगो हिरण्यम् अद्भ्यः सम्भूतममृतं प्रजासु तत्सम्भरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरितिन्दरेयम् अश्वो रूपं कृत्वा यदश्वत्थे तिष्ठा संवत्सरं देवेभ्यो निलाय तत्तेऽन्यक्तं ह्य सम्भरन्तः शतं जीवेव शरदः सवीराः ऊर्जः पृथिव्या अध्युत्थितोऽसि वनस्पते शतविदुषो विरोः अपायो यज्ञयो रसा तव नमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते अधिदेवता प्रत्यधिदेवता सहित ज्येष्ठा नक्षत्राधिष्ठान देवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहित आदित्यग्रहानुग्रहेण शारदा चंद्रमौलीश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रहेण वेद पुरुषानुग्रहेण च समस्त भक्तजनानां सुकुटुम्बानां समान्तवानां सपरिवाराणां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु तथास्तु देशोऽयन्निरुपद्रवोऽस्तु तथास्तु विश्वस्य कल्याणमस्तु तथास्तु चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु भारतसैनिकानां वैदिकमार्गप्रवर्तकानां च वीर्यवत्तारत्वसिद्धिरस्तु विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं शिवरात्रि